नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं वैदिकसूक्तस्य अष्टमभागस्य इन्द्रसूक्तस्य विषये आलोचनां कुर्मः। तर्हि अयान्तु विषयारम्भं करिष्यामः। इन्द्रसूक्तस्य ऋषिः कः? गृत्समदाः। इन्द्रस्य स्थानं कुत्र भवति? अंतरिक्षे। इन्द्रः कस्य स्थानस्य देवता भवति? अंतरिक्षस्थानस्य। इन्द्रसूक्तानाम् अथवा मंत्राणां संख्या कियती? ऋग्वेदे अस्ति 50 उत्तरं 250। वैदिकदेवेषु प्रमुखदेवाः कः भवति? इन्द्रः। आर्याणां राष्ट्रियदेवः कः भवति? इन्द्रः। आर्याणां जातीयदेवता कः भवति? इन्द्रः। इन्द्रः काभ्यां कारणाभ्यां राष्ट्रियजातीयदेवः भवति? कार्यगुणाभ्यां कारणाभ्यां। इन्द्रस्य त्रयः विशेषगुणाः के भवन्ति? महत्कार्यकर्ता, अतिपराक्रमी, असुरयुद्धविजेता इति। महत्कार्यकर्ता देवः कः? इन्द्रः। अतुलपराक्रमी देवः कः? इन्द्रः। असुरात् युद्धे विजेता कः? इन्द्रः। या च काच बलकृतिः देवः कः? इन्द्रः। इन्द्रस्य पिता कः? द्यौः। ऋग्वेदानुसारम् इन्द्रस्य भ्रातरौ कौ? अग्निपुषाणौ। इन्द्रस्य पत्नी का? इंद्राणी अथवा शची। इन्द्रस्य प्रमुखायुधाः कः? वज्रम्। इन्द्रः केन सहाय्येन वृत्रे आक्रमते? मरुता। सोमपानं कृत्वा इन्द्रः कस्मिन् आक्रमते? वृत्रासुरे। इन्द्रः वृत्रे आक्रमणे कृते सति कौ लोकौ कंपितौ भवतः? द्युपृथिवीलोकौ। कस्य आक्रमणेन पर्वताः नष्टाः भवन्ति? इन्द्रस्य। इन्द्राक्रमणकारणात् पर्वताः नष्टाः अभूवन्। तदा तस्मात् पर्वतात् काः प्रवहन्ति? जलनिर्झरिण्याः। ऋग्वेदे इन्द्रस्य
कानि कानि विशेषणानि उक्तानि सन्ति वज्री वज्रबाहुः सचीपतिः शतक्रतुः मरुत्वान् दस्योहन्ति सिप्री हरिश्मश्रुः मनस्वान् वशुपतिः तुविस्मान् इति अद्य एतावत् पर्यन्तम् अष्टमभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः नवमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।